सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पुत्रात् ख्याता इतरा। माण्डूकिमुनेः पत्नी इतरा। तयोः पुत्रः महीदासः। महीदासः तु सर्वदा 12 पठन् लौकिककर्मसु अनासक्तिं वहति स्म। एतस्मात् खिन्नः माण्डूकमुनिः पिङ्गानामिकाम् अन्यां परिणीतवान्। पिङ्गायां 4 पुत्राः जाताः। ते वेदाध्ययनं कृत्वा यज्ञादीन् निर्वहन्तः पिता इव ख्यातिं गताः। महीदासे इतरायां च माण्डूकिमुनेः अनादरः प्रवृद्धः। अतः खिन्ना इतरा आश्रमं परित्यज्य गतवती। पुत्रेण सह अन्यत्र वासम् आरब्धवती च। तथापि पुत्राय उत्तमसंस्काराणां दाने सा प्रवृत्तिं तु न परित्यक्तवती। कदाचित् महीदासस्य जपेन सन्तुष्टः विष्णुः तस्य स्वप्ने प्रत्यक्षीभूय, भोः वत्स, त्वं तु जीवन्मुक्तः असि, तथापि जनन्याः इष्टार्थस्य पूरणं तव कर्तव्यं। गुरूपदेशं विना एव सकलवेदाङ्गज्ञानं तव भविष्यति इति उक्त्वा अन्तर्हितः अभवत्। ततः महीदासः नाममात्रेण गुरुकुले किञ्चित् कालं वासं कृतवान्। ततः वेदाङ्गादिज्ञानं तेन सम्पादितम्। ऋग्वेदभाष्यं, कर्मकाण्डबोधकं, ब्राह्मणग्रन्थं च सः विरचितवान्। तस्य आधारेण सः राज्ञः हरिमेधसः द्वारा यज्ञं कारितवान्। तदीयं वैदुष्यं दृष्ट्वा सन्तुष्टः राजा हरिमेधाः तस्मै प्रभूततया सुवर्णदक्षिणादिकं दत्तवान्। स्वकन्या अपि तस्मै दत्ता तेन। महीदासः ततः प्रतिगत्य प्रवृत्तं सर्वं निवेद्य मातरं नमस्कृतवान्। पुत्रस्य अभ्युदयं दृष्ट्वा इतरा नितरां सन्तुष्टा अभवत्। पुत्रादीन् प्राप्य महीदासः उत्तमं गार्हस्थ्यजीवनं यापितवान्। तेन विरचितः ब्राह्मणग्रन्थः महीदासब्राह्मणत्वेन ख्यातः जातः। तदा महीदासः अवदत्, मम माता प्रतिकूलस्थितौ अपि मम पोषणं कृतवती। पत्युः उपेक्षाम् अनुभवन्ती अपि सा मह्यं सत्संस्काराणां दाने बद्धाधरतां दर्शितवती। एतादृशीं मातृत्वेन प्राप्तवान् अहं धन्यः। अतः इतः परं मया रचितः ब्राह्मणग्रन्थः ऐतरेयब्राह्मणत्वेन निर्दिष्टः भवतु। तन्नाम्ना जनाः मम मातुः श्रेष्ठतां जानन्तु इति। तस्मात् दिनात् स च ब्राह्मणग्रन्थः ऐतरेयब्राह्मणत्वेन निर्दिश्यमानः जातः। स च ग्रन्थः त्यागमय्याः, वात्सल्यमय्याः, स्वाभिमानवत्याः च इतरायाः चरित्रं स्मारयति अद्यापि।